अथ पञ्चमोऽध्यायः सोत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुम् विष्णुं कमलपत्राक्षं ददृशुप्रभयान्वितम् स्तोत्रेण तुष्टुवुर्भक्त्या तद्गदस्वरसत्कृताः देवा ऊचुः जय जयविष्णो रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्दमहायज्ञस्वरूपकमहाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे वेदानाम् उद्धाराधाररूपक सत्यव्रतधराधीशमत्स्यरूपायते नमः जयाकोपारदैत्यारे सुरकार्यसमर्पक अमृताप्ते करेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थमादिसूकररूपधृक् मह्युद्धारकृतोद्योगकोलरूपायते नमः नारसिंहं वपु कृत्वा महदैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै गृहरये नमः वामनं रूपमास्ताय त्रैलोक्यैश्वर्यमोहितम् बलिं सच्चलयामा